नमो नमः सर्वेभ्यः सुहृद्भ्यः। अद्य कौमुद्याः वादिप्रकरणे अष्टापञ्चाशत्तमः पाठः प्रारभ्यते। विगते पाठे अवाच्यालम्बनाविधुर्ययोः इति सूत्रं व्याख्यातं। तेन अवात् परस्यापि स्तन्भेः सकारस्य मूर्धन्यादेशो भवति आलम्बने आविधुर्ये च अर्थे, न तु अन्येषु अर्थेषु। एतद् अर्थद्वयम् अतिरिच्य यदि अन्यः अर्थः अस्ति धातोः तदा षत्वं न भवति, केवलम् आलम्बने अर्थे भवति, आविधुर्ये अर्थे च भवति। यथा यष्टिम् अवष्टभ्य वृद्धस्तिष्ठति। यष्टिम् अवष्टभ्य अर्थात आलम्ब्य, यष्टेः आलम्बनं गृहीत्वा तिष्ठति, स्थातुं प्रभवति। तत्र अवपूर्वकः स्तन्भधातुः आलम्बने अर्थे वर्तते। अतः अवात् परस्य स्तन्भेः सकारस्य षत्वं जातं, षकारयोगे तकारस्य ष्टुत्वे अवष्टभ्य इति क्लेवन्तं रूपमस्ति। आलम्बने अर्थे इदम् उदाहरणमस्ति। एवं आविधुर्ये अर्थे अवष्टब्धा गौः, अवात् परस्य स्तन्भेः सकारस्य षत्वम् अस्ति अत्र सामीप्ये अर्थे। सामीप्यं प्रयोगोपाधिरत्र। धात्वर्थस्तु निरोधः, अवष्टब्धा अर्थात निरुद्धा सती समीपे तिष्ठति गौः, अयम् अर्थः वाक्यस्य जायते। तेन सामीप्यस्य अर्थस्य गम्यमानत्वात् अत्र अवात् परस्य स्तन्भेः सकारस्य षत्वं जातम्। द्वयोः अर्थयोः षत्वस्य उदाहरणे एते प्रदत्ते। यत्र एतौ अर्थौ न स्तः, अपितु एताभ्याम् अन्यः एव अर्थः अस्ति, तत्र षत्वम् अवात् परस्यापि स्तन्भेः न भवति। यथा अवस्तब्धः पुरुषः शीतेन, शीतेन शैत्याधिक्येन पर्याप्त वस्त्ररहितः पुरुषः अवस्तब्धः जडीभूतः इव भवति। अत्र नास्ति आलम्बनम् अर्थः, नापि आविधुर्यम् अर्थः। अतः अत्र अवात् परस्य स्तन्भेः सकारस्य षत्वं न जातं, दन्त्यः एव सकारः अस्ति। उदाहरणे अपि प्रदत्ते द्वयोः अर्थयोः प्रत्युदाहरणम् अपि प्रदर्शितम्। एवञ्च मन्ये अस्य सूत्रस्य अर्थः पूर्णतया अवगतो भवेत्। अवगतः? अग्रे अन्यत् सूत्रं व्याख्यातव्यम्। अग्रिमं सूत्रं वर्तते वेश्च स्वनु भोजने। चत्वारि पदानि अत्र सन्ति। वेः च स्वनः भोजने।
चात् पूर्वसूत्रात् अवात् इत्यनुकर्षणीय अनुवर्तनीय। वेश्च अवाच्च अभ्याम उपसर्गाभ्याम परस्य स्वनः स्वन धातोः सकारस्य अयं शोपदेशो नास्ति। स्वन धातुः शोपदेशो नास्ति। उपदेशे आदि मूर्धन्यः शकारः नास्ति, दन्त्य एव अस्ति। स्वन शब्दे इति धातुः वर्तते भ्वादौ। यल्लक्षणम् उक्तम् अस्ति शोपदेशस्य तल्लक्षणम् अत्र घटितं न भवति। किमस्ति लक्षणं? दन्त्याजन्त शादयः शोपदेशाः एकाचः। दन्त्याजन्त शादयः एकाचः ये धातवः ते शोपदेशाः सन्ति। अत्र सकारात् परः अस्ति वकारः, सः न अच वर्तते नापि दन्त्यः। यतोहि तत्र दन्त्य शब्देन केवल दन्त्यः एव ग्राह्यः, न तु दन्तोष्ठ्यः। श्वष्कादीनां पृथक् ग्रहणात् श्वष्क स्विद स्वद स्वंज स्वप स्मिनः। श्वष्कादिषु पंचसु धातेषु सकारात् परः वकारः वर्तते। सः वकारः दन्तोष्ठ्यः अस्ति। यदि तस्यापि ग्रहणं स्यात् तर्हि कारिकायां पृथक्तया एतेषां धातूनां ग्रहणं अनिवार्यं न स्यात्। किन्तु गृहीताः एते धातवः, तेन किम् आयाति? यद् लक्षणे दन्त्य शब्देन केवल दन्त्यः एव ग्राह्यः। यत्र धातौ सकारात् परः अच अस्ति अथवा केवल दन्त्यः वर्णः अस्ति, तादृशः एकाच धातुः शोपदेशो भवति। अत्र धातुः अस्ति स्वन, अत्र सकारात् परः वर्तते वकारः, सः केवल दन्त्यो नास्ति, अतः अयं शोपदेशो नास्ति। तथापि सूत्रे गृहीतत्वात्, सूत्रेण षत्वविधानात् अस्य अशोपदेशस्यापि धातोः सकारस्य षत्वं भवति। यथा उपसर्गात् शृणोति इति सूत्रे सेनय इति धातुः नाम धातुः आसीत्, तस्यापि षत्वं विहितं, तथैव अस्यापि। केवलं द्वाभ्याम् उपसर्गाभ्यां परस्य स्वनतेः सकारस्य षत्वं भवति, नान्येभ्यः उपसर्गेभ्यः। वि इति उपसर्गात् अव इति उपसर्गाच्च परस्य स्वनतेः सस्य मूर्धन्यो भवति। कदा भवति? भोजने। यदा भोजनम् अर्थो भवति धातोः। धातुस्तु अस्ति शब्दे अर्थे, स्वन शब्दे, परन्तु यदा विपूर्वकः अवपूर्वकः अयं धातुः प्रयुज्यते तदा धातोः अर्थः भवति शब्द सहितं शब्दपूर्वकं वा भोजनम्। ये भोजन काले भोजन क्रियायां भोजन विधौ शब्दं कुर्वन्तः ध्वनिं कुर्वन्तः भुञ्जते, तेषां कृते प्रयोगो भवति विश्वणति अवश्वणति। केचित् जनाः यदा भोजनं कुर्वन्ति तदा सुरसुर सर्सर् इत्येवं प्रकारकं ध्वनिं कुर्वन्ति। विशेषतः यदा हस्तेन करस्य पञ्चाङ्गुलिभिः यदा भोजनं क्रियते
भोजनं च सरसं भवति, रसयुक्तं भवति, सूप सहितम् ओदनं वा भवतु, दधि सहितम् ओदनं वा भवतु, दधि चिपिटान्नं वा भवतु, तदा भोजन काले ध्वनिः कश्चन प्रसरति। अतएव उच्यते सुरसुर इति कृत्वा दुङ्क्ते। तादृश भोजन क्रियायाम् अयं प्रयोगो भवति। कः प्रयोगः भवति? विश्वणति, अवश्वणति। स्वनतेः सकारस्य बि इति उपसर्गात् परत्वे सति, अव इति उपसर्गाच्च परत्वे सति मूर्धन्यादेशो भवति। मूर्धन्यात् षकारात् परस्य नकारस्य अकार व्यवधानेपि अट्कुप्वाङ्नुं व्यवायेपि इत्यनेन णत्वं भवति। तर्हि रूपं जायते विश्वणति, अवश्वणति, देवदत्तः। यदा शब्दपूर्वकं भोजनम् इति अर्थो न भवति तदा षत्वं न भवति, षत्वाभावेन त्वमपि न भवति। तदा रूपं भवति विस्वनति, अवस्वनति। तत्र केवलं शब्दः अर्थः। विस्वनति मृदङ्गः, मृदङ्गः शब्दं करोति। मृदङ्गं वादकः वादयति, सः मृदङ्गः शब्दं करोति इति विस्वनति प्रयोगो भवति, अवस्वनति प्रयोगो भवति। विस्वनति वीणा, वीणा शब्दं करोति, निनादं करोति। यदा केवलं शब्दः अर्थः भवति धातोः तदा षत्वं न भवति। यदा शब्दपूर्वकं भोजनं, भोजनक्रिया अर्थो भवति तदा भवति षत्वम्। स्पष्टः संजातः अर्थः सूत्रस्यास्य वेश्च स्वनो भोजने। वि इत्युपसर्गात् अव इत्युपसर्गाच्च परस्य स्वनतेः सकारस्य मूर्धन्यादेशो भवति यदा भोजनम् अर्थः अस्ति, शब्दपूर्वकं भोजनम्। विश्वणति, अवश्वणति इति उदाहरणं। भोजनार्थाभावे विस्वनति, अवस्वनति, वीणा वा मृदङ्गो वा इति प्रत्युदाहरणम् भवतु। अग्रे सूत्रमस्ति परिनिविभ्यः सेव सित सय सिबु सह सुट् स्तु स्वञ्जाम्। अत्र सूत्रे द्वे पदे स्तः। परिनिविभ्यः इति एकं पंचमी बहुवचनान्तम्, अपरं सेवेत्यादि षष्ठी बहुवचनान्तम्। तत्र सेवादीनां द्वन्द्वः समासो वर्तते। सेवश्च सितश्च सयश्च शिवुश्च सहश्च सुट् च स्तुश्च स्वञ्ज इति च। एतेषां द्वन्द्वे इतरेतरयोगद्वन्द्वे समस्तात् प्रातिपदिकात् षष्ठी बहुवचने सेवसित सय सिबु सह सुट् स्तु स्वञ्जाम् इति रूपम्। अत्र उपसर्गात् इति पदं नानुवर्तनीयम्। सहेः साडः सह इति सूत्रात् सह इति अनुवर्तते, मूर्धन्यः इति अनुवृत्तः। अतः सूत्रस्य अर्थो भवति परिनिविभ्यः परेषाम्। केवलं परि नि वि इति त्रिभ्यः एव उपसर्गेभ्यः परेषाम्, अन्येभ्यः उपसर्गेभ्यः परेषां न। सूत्रे ये उपसर्गाः उच्चारिताः परि नि वि इति एतेभ्यः
त्रिभ्यः उपसर्गेभ्यः एव परेषां सेवादीनां ये सन्ति सेवादयः सेव सित सय सिवु सह सुट् स्तु स्वञ्ज इत्येषाम्। अत्र सर्वे धातवः न सन्ति। सेव इति धातुरस्ति, शिवु इति धातुरस्ति, सह इति धातुरस्ति, स्तु स्वञ्जौ एतौ धातुस्तः। सित सय इति कृदन्तं रूपमस्ति। सिंहबन्धने इति धातोः अक्तौ प्रत्ययान्तं रूपमस्ति सित, अच् प्रत्ययान्तं रूपमस्ति सय इति। अग्रे सुट् इति च आगमः अस्ति। अन्ये सर्वे धातवः सन्ति। एतेषां सेवादीनां किं भवति? सकारस्य मूर्धन्यादेशो भवति षकारः। अतः अर्थः कृतः परिनिबिभ्य परेषां येषां सस्य शः स्यात्। अग्रे उदाहरणं दत्तम् अस्ति निषेधति। एतत् उदाहरणम् अस्य सूत्रस्य नास्ति। परिनिबिभ्य इति सूत्रस्य उदाहरणं नास्ति। इदम् उदाहरणम् अस्ति उपसर्गात् सुनोति इत्यादि सूत्रस्य। उपसर्गस्थात् निमित्तात् परस्य सुनोत्यादीनां सकारस्य मूर्धन्यादेशो भवति। तत्र सुनोत्यादिषु सेध इति उक्तम् अस्ति। सुनोति सुबति स्यति स्तौति स्तौबति स्था सेनय सेध। शब्दविकरण विशिष्टः सेध इति गृहीतः अस्ति। तेन दैवादिकस्य निवृत्तिर्जायते। दिवादौ शिधु संग्राद्धौ वर्तते, तस्य ग्रहणम् अत्र नास्ति। अपितु द्वादौ यौ शिध धातु वर्तेते। एकः शिधगत्यां प्रकृतः, अपरः आगामी शिधु शास्त्रे मांगल्ये च। एतयोः धातोः ग्रहणम् अत्र अस्ति। तस्य उदाहरणं वर्तते निषेधति। नि इति उपसर्गस्थात् निमित्तात् इणः इकारात् परस्य सिद्ध धातोः सकारस्य मूर्धन्यादेशे निषेधति इति रूपम्। एवं प्रतिषेधति, निषेधः प्रतिषेधः, निषिध्य प्रतिषिध्य, निषेधकः प्रतिषेधकः। अन्येभ्यः अपि उपसर्गेभ्यः परस्य भवति। अधिषेधति, अपिषेधति, अतिषेधति, विषेधति। यदि गत्यर्थः अस्ति तर्हि निषेधं वक्ष्यति। सेधतेर्गतौ तदा न भवति सेधतेः सकारस्य षत्वं। गंगां विषेधति, विषेधति गच्छति। गतौ अर्थे षत्वं न भवति। अग्रे सूत्रम् आयास्यति। गतेः भिन्ने अर्थे षत्वं भवति। भवतु नाम। तो निषेधति इति तु उपसर्गात् सुनोति इति सूत्रस्य उदाहरणं तदैव उक्तम् आसीत्। उपसर्गात् सुनोति इति सूत्र व्याख्यावसरे इदानीं परिनिबिभ्यः इति सूत्रं सोदाहरणं व्याख्यातव्यम्। सेव धातुः सकारस्य सत्वं भवति। सेव धातुः शेब्रि सेवने द्वादौ वर्तते। अयम् आत्मनेपदी अस्ति, सेट् अस्ति, शब विकरणः अस्ति। अतः सेवते इति रूपं भवति लटि। लृटि सेविष्यते, लोटि सेवताम् इत्यादीनि। तत्र परि इति उपसर्गात् परः, नि इति उपसर्गात् परः, वि इति उपसर्गाच्च परः यदा धातुः अस्ति तदा तस्य सकारस्य षत्वं भवति। परिषेवते, निषेवते, विषेवते। लुटि
परिसेविता निषेविता विसेविता लृटि परिसेविष्यते निषेविष्यते विसेविष्यते लोटि परिसेवतां निषेवतां विसेवताम् इत्येवं प्रकारेण अस्य उदाहरणानि भवन्ति। अग्रे अस्ति सित उक्तं यत् तान्तम् इदं रूपं सित इति स्वरूपग्रहणं कर्तव्यं। सित इत्यस्य अक्तौ प्रत्ययान्तस्य शींबन्धने इति धातुः। शींबन्धने इति धातुः द्वयोः गणयोः वर्तते। श्नु विकरणः अपि अस्ति स्वादिगण पठितः शींबन्धने उभयपदी वर्तते इत्वात् सिनोति सिनुते इति रूपं भवति। किंच श्ना विकरणः अपि अस्ति अयं धातुः क्रियादिगणे पठितः तत्रापि इत्वात् उभयपदी वर्तते सिनाति सिनीते इति रूपं तत्र भवति। एतेषां रूपाणां शीं धातोः लडादिषु लकारेषु दशसु यानि रूपाणि भवन्ति तेषां षत्वं न भवति यतोहि अत्र सित इति स्वरूपग्रहणं कृतम् अस्ति। तान्तं यद् रूपं सी धातोः सित इति तत्रैव षत्वं भवति। तौ प्रत्ययः अस्ति कृत् प्रकरणे पठिष्यन्ति निष्ठासंज्ञकः क्तवतु निष्ठा इति सूत्रेण क्तौ प्रत्ययस्य क्तवतु प्रत्ययस्य च निष्ठा संज्ञा भवति। निष्ठा इति सूत्रेण भूतकालिक क्रियावाचकात् धातोः क्तवतु एतौ निष्ठा संज्ञकौ प्रत्ययौ भवतः। तत्र क्तवतु प्रत्ययः कर्तरि अर्थे भवति। क्तश्च प्रत्ययः भावकर्मणोः औत्सर्गिकतया भवति। यथा गतवान् इत्यत्र गम धातोः क्तवतु प्रत्ययः कर्तरि गतम् इत्यत्र क्तौ प्रत्ययः कर्मणि भावे वा। सी धातुः क्तौ प्रत्ययः क्तौ प्रत्ययस्य कित्वात् गुणाभावः रूपं भवति सित इति प्रातिपदिकम्। तस्मात् पुल्लिंगे सितः स्त्रीलिंगे सिता नपुंसकलिंगे सितम् इति रूपं भवति। तत्र परि इत्यादि उपसर्ग योगे षत्वं भवति। षत्वे कृते रूपं भवति परिशीतः निशीतः विशीतः इति। अन्येभ्यस्तु उपसर्गेभ्यः परस्य न भवति इति उक्तमेव प्राक्। यथा सित इति स्वरूपग्रहणं तथैव सय इत्यपि स्वरूपग्रहणम्। अयमपि सिंह धातोः एव प्रयोगः। अत्र अच् प्रत्ययः वर्तते कृत् संज्ञकः। स च अच् प्रत्ययः एरच् इति सूत्रेण वा भवतु विवर्णान्तात् धातोः अच् प्रत्ययः भवति। चयः जयः इति यथा तथैव सयः। ची धातुः इकारान्तः तस्मात् अचि चयः इति रूपम्। अचि प्रत्यये धातोः इकारस्य गुणे अयादेशे वर्ण सम्मेलने स्वादित्पत्तौ चयः इति रूपं भवति। जी धातोः जयः भवति तथैव सी धातोः सयः भवति। अथवा पचादित्वात् वा अच् क्रियताम्। पचादित्वात् अपि अच् प्रत्ययः भवति। तत्र सय शब्दस्य यः धात्ववयवः सकारः तस्य सकारस्य परि इत्यादि उपसर्गेभ्यः परस्य मूर्धन्यादेशो भवति। अनेन सूत्रेण तदा रूपाणि भवन्ति परिषयः निषयः विषयः। विषय शब्दस्तु नितान्तं प्रसिद्धः। विषय शब्दे अनेनैव सूत्रेण सकारस्य मूर्धन्यादेशः अस्ति विषयः। एते त्रयः प्रयोगाः। सित शब्दस्य
प्रयश्च प्रयोगः स शब्दस्य। अग्रे वर्तते शिवु अयं धातुः। शिवु तंतु संताने दिवादिगणे पठितः शन विकरणः सीव्यति इति रूपं भवति। यथा दिवु धातोः दीव्यति तथैव शिवु धातोः सीव्यति। अयं धातुः शोपदेशः अस्ति। उपदेशावस्थायाम् आदिः षकारः मूर्धन्यः वर्तते, तस्य धात्वादेशः सः इति सूत्रेण मूर्धन्यस्थाने दन्त्यः आदेशो भवति, शिव भवति, उकारः इत्संज्ञकः अस्ति। शिव धातोः लटि शपं बाधित्वा श्यनि शनः ङित्वात् उपधा गुणाभावे किंति च इति गुणनिषेधे इकारस्य उपधाभूतस्य दीर्घो भवति। किमस्ति सूत्रं दीर्घविधायकं वदन्तु। पठितम् अस्ति भवद्भिः। दिव्यति शिव्यति इत्यत्र धातोः इकारस्य दीर्घो भवति न, केन सूत्रेण भवति? हलि च रेफान्तस्य वान्तस्य धातोः उपधाभूतस्य इकारस्य इकः दीर्घो भवति। हल् परः वर्तते यकारः, तस्मिन् परे वान्तः धातुः अस्ति। शिव धातुः शिव धातुः तस्य उपधाभूतः यः इकारः तस्य दीर्घो भवति, रूपं भवति सीव्यति। अत्र तु धातोरेव ग्रहणम् अस्ति। तस्य धातोः सर्वेषु तिङ्क्षु वा कृत्सु वा प्रत्ययेषु षट्सु तिङन्तानां वा कृदन्तानां वा सर्वेषां प्रयोगाणां सकारस्य षत्वं भवति परिनिभिभ्यः उपसर्गेभ्यः परत्वे सति। तर्हि अस्य उदाहरणं दातव्यं। परिशीव्यति, निशीव्यति, विशीव्यति। अग्रे सः अयमपि धातुरस्ति। शः मर्षणे धातुरस्ति। अत्र शः इत्यत्र अन्त्यः यः अकारः शः शप निर्देशो वा उच्चारणार्थो वा इति व्याख्यात्रीणां मध्ये मतभेदो वर्तते। यदि मन्यते शप विकरण विशिष्ट निर्देशः वर्तते सः इति, तदा तु भुवादौ यः शः मर्षणे धातुरस्ति शप विकरणः तस्यैव सकारस्य मूर्धन्यादेशो भविष्यति। भुवादौ शः मर्षणे इति धातुः अस्ति आत्मनेपदी, तस्मात् लटि सहते इति रूपं भवति। तत्र परि इत्यादि उपसर्ग योगे परिशाहते, विशाहते, निशाहते इति रूपाणि जायन्ते, षत्वं भवति इति एकं मतम् अस्ति। शब्द विशिष्टस्यैव षत्वं, यदि शब्द विकरण सहित निर्देशः सः इति मन्यते तदा यः सः धातुः शन विकरणः अस्ति। शः शुः चक्यर्थे, चक्यर्थस्तृप्तिः दिवादौ पठितः। तृप्तौ अर्थे सः धातुः अस्ति। सः परस्मैपदी वर्तते शन विकरणः, तस्य रूपं भवति सह्यति। तदा तस्य सह्यतेः सकारस्य षत्वं न भविष्यति। कुतः? शब्द विकरणाभावात्। यदि मन्यते सः इति शब्द विकरण विशिष्टस्य ग्रहणं, तदा सह्यति इत्यस्य सकारस्य मूर्धन्यादेशो न भविष्यति। तदा परिसह्यति, निसह्यति, विसह्यति दन्त्यः एव सकारः स्थास्यति इति एकं मतम् अस्ति। किन्तु
मतान्तरम् अपि अस्ति। अन्ये केचन व्याख्यातारो मन्यन्ते यत् नहि सः इत्यत्र यः अकारः सः उच्चारणार्थ एव न तु शप विकरण निर्देशः। तर्हि यः यः धातुः यत्र यत्र सः धातुः वर्तते तत्र तत्र पठितस्य सः धातोः सकारस्य मूर्धन्यादेशो भविष्यति। यथा बहुवादिकस्य भविष्यति तथैव दैवादिकस्यापि तदा परिषह्यति निषह्यति विषह्यति एते प्रयोगाः भवन्ति। शाहमर्षणे अयं धातुः चुरादौ अपि पठितः अस्ति। आधृषीयः आधृषीयत्वात् निज विकल्पे न भवति। अणिचि कृते साहयति इति रूपं भवति। अणिज भावे शपि सहति इति रूपं भवति। तस्यापि भविष्यति षत्वम्। यदा मत वैभिन्यं वर्तते तदा शिष्टानां ये प्रयोगाः ते प्रमाणं भविष्यन्ति। यदि शिष्टाः पुरुषाः विद्वांसः ये प्रामाणिक रूपेण लोके गृह्यन्ते तेषां यदि षत्व विशिष्टः प्रयोगः तदा सः साधुः। यदि षत्वरहितः प्रयोगः तदा सोऽपि साधुः इति प्रयोगानुसारं अस्माभिः रूप निर्धारणं कर्तव्यम्। व्याख्यातारस्तु उभयथा व्याचक्ष्यते। ज्ञातं यदि शप विकरण विशिष्टस्य ग्रहणं मन्यते तदा केवलं भौवादिकस्य भवति न दैवादिकस्य षत्वं भवति। यदा उच्चारणार्थः अकारः इति मन्यते तदा सर्वेषां सह धातूनां षत्वं भवति। अग्रे सुट् वर्तते। अयम् आगमः अस्ति। सुट् आगमः अस्ति। सुडागम विधायकं सूत्रं वर्तते। संपरिभ्यां करोतौ भूषणे संस्करोति परिष्करोति। करोति इति क्री धातोः रूपं परस्मैपदे लटि लकारे तत्र सम इति उपसर्ग योगे समः परस्य क्री धातोः सुडागमो भवति। शुट् टित् वर्तते। टित्वात् धातोः आदिः भवति। सम स करोति रूपं सिद्ध्यति संस्करोति। संधि प्रकरणे पठितं संस्कर्ता विस्तरेण संस्कृतं संस्कारः संस्कृतिः। सर्वेषु प्रयोगेषु त्रिधातोः सुडागमः अस्ति। ज्ञातम्। अत्र तु षत्वं सुटः यः मूर्धन्यादेशः स तु परि नि वि इत्येभ्यः इत्येतेभ्यः एव उपसर्गेभ्यः परस्य भवति। अतः सम इति उपसर्गात् परस्य तु सुटः मूर्धन्यादेशावसरः नास्ति। परि इति उपसर्गात् परस्य भवति षत्वं। परिष्करोति। परि इति उपसर्गात् परस्य करोतेः सुडागमे कृते परि स करोति इत्यत्र सकारस्य सुटः अनेन सूत्रेण मूर्धन्यादेशे परिष्करोति इति रूपं भवति। एवं अन्यौ यौ उपसर्गौ स्तः ताभ्यां परस्तु सुडागमः नास्ति। अतः परि इति उपसर्गात् परस्यैव सुटः सकारस्य षत्वं ज्ञातव्यम्। अग्रे स्तु स्वञ्ज एतौ धातु अत्र उक्तौ तत्र विषये अयं प्रश्नः भवितुम् अर्हति यत् एतौ धातु तु उपसर्गात् शृणोति इति सूत्रे उक्तौ एव। अतः सर्वेभ्यः उपसर्गेभ्यः
परयोः स्तु स्वञ्जोः धात्वोः सकारस्य षत्वम् उपसर्गात् सुनोति इति सूत्रेण सिद्धम् एव। पुनः अत्र सूत्रे परिनिविभ्यः इत्यत्र अनयोः ग्रहणं किमर्थम्? यदा सर्वेभ्यः उपसर्गेभ्यः उपसर्गात् सुनोति इति सूत्रेण षत्वं भविष्यति तदा परिनिविभ्यः परेभ्यः परिनिविभ्यः परस्यापि स्तु धातोः परस्यापि स्वञ्ज धातोः षत्वं तेनैव भविष्यत्येव। अत्र सूत्रे अनयोः ग्रहणं किमर्थम् इति प्रश्नः। तस्य उत्तरम् अस्ति यत् अग्रे अड् व्यवधाने षत्व विधायकं सूत्रम् अस्ति शिवादीनां वाड् व्यवायेपि आगमिष्यति। अग्रे अस्ति शिवादीनां वाड् व्यवायेपि अग्रे आयास्यति। शिवादीनां शिवादयः के सन्ति? शिबु सः सुट् स्तु स्वञ्ज एते शिवादयः सन्ति। शिवादिः येषां ते शिवादयः। एतेषां शकारस्य अड् व्यवधानेपि षत्वं विकल्पेन भवति। परिनिविभ्यः उपसर्गेभ्यः परयोः अनयोः धात्वोः सकारस्य अड् व्यवधाने षत्व विकल्पं कर्तुम् अत्र सूत्रे ग्रहणम् अस्ति। यदि अत्र ग्रहणं न क्रियेत तर्हि उपसर्गात् सुनोति इति सूत्रेण यः षत्व विधिः प्राप्तः तस्य अड् योगे अड् व्यवधाने प्राक्षिता दड् व्यवायेपि इति सूत्रेण नित्यमेव षत्वं स्यात्, न तु परिनिविभ्यः परयोः अनयोः धात्वोः अड् व्यवधाने विकल्पेन स्यात्। अतः विकल्पेन षत्व विधानार्थम् अत्र पुनः एतयोः धात्वोर्ग्रहणम् अस्ति। मन्ये समयः सञ्जातः, अत्रैव पाठविरामः कर्तव्यः। ओम शांति शांति शांति।